ॐ सङ्कोष्ठनाशं गणेशस्तोत्रम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तपाशं स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिण्डाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यायां यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रं स्वार्थी लभते गतिम् जपेत् गणपतिस्तुतिं षष्ठीर्मासः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टेऽध्यायो ब्राह्मणेभ्यश्च लिखिताय समर्पयेत् तस्मद्विद्या भवेत् सर्वा गणेशस्वप्रसादात् इति श्रीनारदपुराणे सङ्कष्टनाशं गणेशस्तोत्रं सम्पूर्णम्।